श्री विष्णु स्तोत्रम् किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्री शालिग्राम स्तोत्रम्। ओम अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर्वाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तूयं ब्रह्महत्यां व्यपूहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलम् आप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। स्खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नो प्रचारस्य शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकयसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्।
कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति य वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं च देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं च तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे चतुर्णं ध्रुवं ललाटे शेषभोगस्तु शिरूपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीन्द्रसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे च मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् श्रीशिवपञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं
यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्री शालिग्राम स्तोत्रम्। ओम अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर्वाच श्री देवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्री भगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितां केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तूयं ब्रह्महत्यां व्यपूहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। स्खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नो प्रचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकयसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन
लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति य वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं च देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं च तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे चतुर्णं ध्रुवं ललाटे शेषभोगस्तु शिरूपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीन्द्रसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे च मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् श्रीशिवपञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय
पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम्। ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तूयं ब्रह्महत्यां व्यपूहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलम् आप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारेः। प्राप्नोति यज्ञायुतकोटिपुण्यं स्खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नो प्रचारस्य शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकयसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्च
चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति य। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं च देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं च तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे चतुर्णं ध्रुवं ललाटे शेषभोगस्तु शिरूपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च। लग्नचक्रे भवेद्यादिर्विदारे च मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा। सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात्। श्रीशिवपञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय
तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम्। ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोऽस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तूयं ब्रह्महत्यां व्यपूहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलम् आप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। स्खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नो प्रचारस्य शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकयसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्।
नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति य वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं च देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं च तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे चतुर्णं ध्रुवं ललाटे शेषभोगस्तु शिरूपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे च मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् श्रीशिवपञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय
दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्री शालिग्रामस्तोत्रम्। ओम अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर्वाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितां केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तूयं ब्रह्महत्यां व्यपूहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। स्खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नो प्रचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकयसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं
तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति य। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं च देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं च तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे चतुर्णं ध्रुवं ललाटे शेषभोगस्तु शिरूपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च। लग्नचक्रे भवेद्यादिर्विदारे च मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा। सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथक् वर्णस्सु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात्। श्रीशिवपञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय
पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।